नमो नमः जय गणपति बप्पा मोरया श्री मंगल मूर्ति मोरया जय गणपति बप्पा मोरया श्री मंगल मूर्ति मोरया जय गणपति बप्पा मोरया शंखस्य एकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः विघ्ननाशो गणाधिपः धूम्रकेतु गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयात् विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटेश्चैव विघ्नः तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सिद्ध्यर्थं पूजतो यः सुरासुरैः सर्वविघ्नहस्तमये गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनो हरिः वदेवलग्नं सुदिनन्तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीविजयोर्भूतिर्योगामितिरमतिरमम सर्वेष्वारङ्गकारेषु श्रीभुवनेश्वरा देवादिसङ्गमः शम्भे सानद